मे कृष्णवच्चिञ्च मे ग्राम्याश्च मे प्रसव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिष्ठ मे भूतञ्च मे भूतिष्ठ मे वसुत मे वसतिष्ठ मे कर्म च मे शिष्टिष्ठ मे भ्रष्टमयेमष्टम इतिष्ठ मे गतिष्ठ मे अग्निष्टम इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे पश्चात मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे श्विनौ च मे इन्द्रश्च मे मरुदश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंसश्च मे रश्मिश्च मे दाभ्यश्च मे दिवदेशो भागोसश्च मे इन्द्रयामश्च मे इन्द्रवाजवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थीच मे आकृणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे रुद्रग्रहाश्च मे जग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे वदश्च मे हारयोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्टियाश्च मे सुदश्च मे चमसाश्च मे ग्रावारश्च मे स्वरमश्च मे परमाश्च मे धिषमने च मे द्रोणकलशश्च मे वाजव्यानित मे पूतवर्षनाथवनीयश्च मे अभिज्ञानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचसाश्च मे बृहश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे रकश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे जुदश्च मे जदिश्च मे ज्योष्ठ मे शक्वरीरङ्गलयोदशिश्च मे यज्ञेन कल्पन्तां मृत्य मे सामच मे यजुश्च मे दीक्षा च मे तमश्च मर्दश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्ग्रहन्तरेश मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे द्वित्यवाच मे द्वित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच मे तुर्यौही च मे पष्ठावाच मे पष्ठौही च मे उक्षा च मे वशा च मे रजभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पताम्।